तत्पुरुष मुखाय नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्भकाय त्रिपुरांधकाय त्रिकालाग्नि कालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम तत्पुरुष मुखाय नमः ध्यायामि ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो ईशानादिमुखाय नमः प्रदोषकाल प्रार्थनापूर्वकनमस्कारानि समर्पयामि रत्नसिंहासनानि समर्पयामि तत्वात्मने गंधारीं परिकल्पयामि हम आकाश तत्वात्मने पुष्पालीं परिकल्पयामि वायु तत्वात्मने भूपालीं परिकल्पयामि सांभ सदा शिवदेवतायै नमो नमः पृथ्वी तत्वात्मने गंधम आकाश तत्वात्मने पुष्पम वायु तत्वात्मने भूपालीं परिकल्पयामः उषतीरिव मातरः तस्मा अरंगमा ममः यस्य क्षजाय जिन्वधा आको जनय धाजनः उपजारके रस्नाना सांब सदा शिवदेवताजै नमो नमः पृथ्वी तत्वात्मने गंधम आकाश तत्वात्मने पुष्पम वायु तत्वात्मने धूपम ब्रह्मण उपहारती एकधैव यजमान आयुस्तेजो तथा ते सम्राजं प्रतिराजं तपस्तेजा देवता महापरिपादय क्रमासहिता श्री सत्यनारायण स्वामिने नमः सांब सदा शिव देवता व्यो नमः मंगल नीराजनानीं दर्शय नमस्कारं चेसुकोंडि श्री पार्वती ब्रह्मानीं प्रकल्पयामि पुजार्केन स्नानां धर्मते शुद्ध आचमनानीं समर्पयामि संगदे नमस्ते रुद्रमुन्यव उतो दक्षवे नमः नमस्ते अस्तु दन्वने बाहुभ्यादते नमः यादक्षु शिवतमा प्रीमहे असव्यो वसत्पति नीलग्रीवो विरोहितः तैलं रूपा अदृशं तदृशं मुदहार्यः तैलं पुष्पा भूता सदृष्टो मृणजालिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे प्रमुञ्च धन्वनस्वभुभजोरात्रिजोर्ज्यां याश्च देहस्त इषवपराता भगवो वप अवतत्यतनुस्वगुं सहस्राक्ष
शते शुते ऋषिर्जशल्या नामका शिवो न सुमना भव ेतुष्टमस्ते भूपते धनु तयास्मतस्वयक्ष्मया परिभुजा नमस्ते अस्वायुधायाय भूर्भुवस्व नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्भकाय त्रिपुरान्तकाय त्रिकालाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनाने दिशां दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां रुद्रायान्नादिभ्यः क्षेत्राणां पतये नमो नमः सूताय सन्ध्याय वनानां पतये नमो नमो विजाय कक्षानां पतये नमो नमो भुवन्तये वारिवस्कृताय वो कुभाय निशिङ्गिने स्तेनानां पतये नमो नमो निशङ्घिन इषतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताशूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकादिभ्यो जिगागुं सद्योमुष्णतां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानां पतये अपरा पुष्पायाश्च पुष्पिणे बृहस्पति प्रसूतास्तानमञ्चमन्तगुम्वसः सांभ सदा शिवदेवतायै नमो नमः। पञ्चामृतेन स्नानान्तरमिति फलोदकेन स्नानम् अपरापुष्पायाश्च पुष्पिणे बृहस्पति प्रसूतास्थानमञ्चमन्तगुम्वसः यः परे वीर्या अपरा पुष्पायाश्च पुष्पिणे बृहस्पति प्रसूतास्थानं स्वन्तगुं वसः बृहस्पति प्रसूतास्थानो मुञ्चदन्तकं वसः शालाक्षीरण्डपूर्णा समेत श्रीविश्वनाथस्वामिने नमो नमः। रमासहित श्रीसत्यनारायणस्वामिने नमो नमामि। फलोदकेन स्नानान्तरमिति आचमनानेन सत्प्रजामि शान्तिः। कालहर कष्टहर दुःखहर धारित्र्यहर सर्वपापहर हर शम्भोराधनं करिष्यामः। सांब सदाशिवदेवताभ्यो नमः। पञ्चामृते स्नानानि हिंसवत्प्रजामि स्नानां थरविते आचमनानि हिंसवत्प्रजामि।
आलहर कष्टहर दुःखहर धारित्र्यहर सर्वपापहर हर शम्भोराधनं करिष्यामः। ॐ शान्ति शान्ति शान्तिः। पञ्चामृतैरस्नानां करोति शुद्ध आचमनालयं समर्पयामि। भोल् पार्वतीपतये हर हर महादेव हर हर शम्भो शङ्कर। अथ श्रीचन्दनगन्धोदकेन स्नानम्। पतये नमो नमो मद्वृषाय विव्याधिनेन्नाथ। पतये नमो नमो हरिकेशायोपवीदिने। पतये नमो नमो जगता। नमो नमो रुद्राय तथा विने क्षेत्राः। पतये नमो नमस्ताय हन्त्याय मनाः। पतये नमः रोहिताय स्थपतये वृक्षाणाम्। पतये नमो नमो भूमे पतये नमो नमो कपुभाय नृसिंहिने। श्रीनाथां पतये नमो नमो नृसिंहिन शतिपते। तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तागूणां जगापुं सज्जोष्टदां। पतये नमो नमो विष्णुशिने गिरिचराय कुलुञ्छाधां। पतये नमः भूर्भुवस्वः भूर्भुवस्वः त्र्यम्भकं यजामहे। सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान्। मृत्योर्मुक्षीयमामृतात्। साम्भ सदाशिवदेवतायै नमो नमः। भस्मविदेवनानीं समर्पयामि। देवस्य पुत्रे नमः। ईशानस्य देवस्य पुत्रे नमः। पशुपतये देवस्य पुत्रे नमः। साम्ब सदा शिवदेवतायै नमो नमः। स्मविदेवनानीं समर्पयामि। शुम्भवे नमो नमः। Thank you.
रजं भगं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनान् मृत्योर्मक्षीयमामृतात् श्रीसाम्ब सदा शिवदेवतारे नमो नमः प्रभासहिता श्रीसत्यनारायणस्वामिने नमो नमः भस्मविलेपनानीं समर्पयामि वीरादनम् अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशरणेभ्यो नमस्ते अस्वरुद्ररूपेभ्यः मङ्गलनीराजनं दर्शयामि श्रीपार्वतीपतये हर हर महादेव हर हर शम्भो शङ्कर शिवाय विष्णुरूपाय नमोस्परन्ताय सहस्रमूर्तये सहस्रपादारिशिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमो नमः ॐ शान्ति शान्ति शान्तिः नमासहिता श्रीसत्यनारायणस्वामिने नमः उपचारकेन स्नानानीं समर्पयामि नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातकिशुशिवतमा शिवं भगवते धनुः शिवा नमस्ते रुद्रभ्यवक्तो दशवे नमः नमस्ते अस्तु नन्दने बाहुभ्यामुदते नमः यातकिशुशिवतमा शिवं भगवते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापापकाशिनी तजानस्तनुभाषन्धमया गिरिशन्ताभिचाकषीः यानुषं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि पुंसे पुरुषं जगत् शिवं भगवते धनुः शिवाशरव्यायातवतया नो रुद्रमृणया रुद्रशिवा तनोरघोरापापकाशिनी महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्नि काराय कालाग्नि रुद्राय नीलकण्ठाय मृत्युं जयाय सर्वेश्वराय सदाशिवाय ॐ शान्ति शान्ति शान्तिः श्रीपार्वतीपतये हर हर महादेव हर सत्पजाम शुद्ध आचमनाने सत्पजामे आपौष्टाव यो भवस्तान भूते तथातरा महिरणाय चक्षसे यो वश्वतभूतसः आपो जनजधाधनः रूपवतये नमः चतुर्वेदात्मकारे नमः विष्णवे नमः अच्युतारे नमः पद्मिनी प्रियारे नमः धरापतये नमः सुरपतये नमः निर्मलाये नमः देवपूजिताये नमः चतुर्भुजाये नमः चक्रधराये नमः त्रिधाम्ने नमः त्रिगुणाश्रयाये नमः निर्विकल्पाये नमः निष्कलङ्काये नमः निरन्तराये नमः पापग्नाये नमः भक्तवत्सलाये नमः
त्रिविक्रमायै नमः शिंशुमारायै नमः जटामकुटनीलमेघश्यामतरवे नमः परं ज्योतिषे नमः बिल्वपत्रार्चनप्रियायै नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशायै नमः महासेनजनकायै नमः चारुविक्रमायै नमः रुद्रायै नमः भूतपतये नमः स्थानवे नमः प्रमासहित श्रीसत्यनारायण नानाविध परिमल पत्रपुष्पार्क्षताने पुष्पमालिकाने पुष्पांजले समर्पयामि श्रीसत्यनारायणस्वामिदेवतायै नमो नमः अमृतापिर्वेधनानि परिकल्पयामि संरक्षाल्यपाधं प्रक्षाल्याम्भे आचमनाने समर्पयामि शुद्धाचमनाने समर्पयामि सुवर्णदक्षिणायुक्ताम्बूलाने समर्पयामि मङ्गलनीराजनम् श्रियकांताय कल्याणनिधयेर्धयेर्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् समासहिता श्रीसत्यनारायणस्वामिने नमो नमः मङ्गलनीराजनाने धर्षजाने जय लक्ष्मी रमण गोविंदा गोविंदा छत्रेण आच्छादयामि चामराभ्यां वीरिदयामि नृत्यं दर्शयामि गीतानि श्रावयामि समस्त राजोपचार भक्षोपचार शिक्षोपचार मंत्रोपचार दैवोपचार पूजयात्मकः सर्वं श्री रमासहित श्री सत्यनारायण स्वामी देवतायै नमो नमः सुप्रीतो सुप्रसन्नो वरदो भवन्तो ఈ నాలుగవ అధ్యాయంలో ఈ మామ అనుడిద్దరు కూడా సంతోషంగా వాళ్ళ దేశాన్ని వాళ్ళు ప్రయాణం చేస్తున్నారు. వాళ్ళ దేశాన్ని వాళ్ళు బయలుదేరారంట ఒక పడవలు. కాసేపటి తర్వాత ఆ నది మధ్యలో పడవల్ని కాసేపు ఆపేసి ఒక దగ్గర సేద తీర్చుకుంటున్నారు వాళ్ళిద్దరు కూడా. వాళ్ళిద్దరు మాట్లాడుకుంటూ ఈ విధంగా అనుకుంటున్నారు, నిజానికి ఎవరైనా కారాగృహంలో ఉంటే వాడు సమయాన్నంతా వృధా చేసుకుంటారు, ఎంతో ధనాన్ని కోల్పోతారు. కానీ ఆ మహారాజు మాత్రం మనని కారాగృహంలో పెట్టుకొని మరీ మనం వ్యాపారం చేస్తారాత్రాయ శ్రీమద్ వెంకటనాదాయ శ్రీనివాసాయ శ్రీసత్యనారాయణ స్వామిని నమో నమః ఆనందకర్పూరమంగళనీరాధనానే ధర్షజానే వామదేవాయ నమో జ్యేష్ఠాయ నమశ్రేష్ఠాయ నమో రుద్రాయ నమః కాళాయ నమో బలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమదనాయ నమః సర్వభూతనమనాయ నమోన్మనోన్మనాయ నమః ఘోరేభ్యో నమస్తేభ్యనూపేభ్య సాంబ సదా శివదేవతాయై నమో నమఃకర్పూరమంగళనీరాజనానే ధర్షయామి. సమాదిత్యవర్ణం తమసస్తు పారే